नमः सर्वेभ्यः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। अद्यतनविषयः अस्ति तेजसः निरूपणं, तेजसः लक्षणं। गतवर्गे जलस्य लक्षणम् अस्माभिः दृष्टमासीत्। उष्णस्पर्शवत् तेजः तच्च द्विविधं, नित्यम् अनित्यं च। नित्यं परमाणुरूपम्, अनित्यं कार्यरूपं, पुनः त्रिविधं शरीरेन्द्रियविषयभेदात्। शरीरम् आदित्यलोके प्रसिद्धम्, इन्द्रियं रूपग्राहकं चक्षुः कृष्णताराग्रवर्ती। विषयः चतुर्विधः, भौम दिव्य औदर्य आकरजभेदात्। भौमं वन्यादिकम्, अबिन्दनं दिव्यं विद्युदादि। भुक्तस्य परिणामहेतुः उदर्यम्, आकरजं सुवर्णादि। इति अत्र तर्कसङ्ग्रहस्य मूलवाक्यम्। इदानीं दीपिकायां किम् अस्ति इति वयं पश्यामः। तर्कसङ्ग्रहदीपिकायां तत्र तेजसः लक्षणम् आह उष्णस्पर्शवत् इति। उष्णं जलम् इति प्रतीतेः तेजः सम्बन्ध अनुविधायित्वात् न अतिव्याप्तिः। विषयः विभज्यते भौम इति। ननु सुवर्णं पार्थिवं पीतत्वात् गुरुत्वात् हरिद्रादिवत् इति चेत् न। अत्यन्त अनलसंयोगे सति घृतादौ द्रवत्वनाशदर्शनेन, जलमध्यस्थघृतादौ द्रवत्वनाश अदर्शनेन, असति प्रतिबन्धके पार्थिवद्रव्य द्रवत्वनाश अग्निसंयोगयोः भावावधारणात् स्वर्णस्य अत्यन्त अनलसंयोगे सति अनुच्छिद्यमानद्रवत्व अधिकरणत्वेन पार्थिवत्व अनुपपत्तेः। तस्मात् पीतद्रव्यद्रवत्वनाश प्रतिबन्धकतया द्रवद्रव्यान्तरसिद्धौ नैमित्तिकद्रवत्व अधिकरणतया जलत्व अनुपपत्तेः। रूपवत्तया वायवादिषु अनन्तर्भावात् तैजसत्वसिद्धिः। तत्र उष्णस्पर्शभास्वररूपयोः उपस्तम्भकपार्थिवरूपस्पर्शाभ्यां प्रतिबन्धात् अनुपलब्धिः। तस्मात् सुवर्णं तैजसम् इति सिद्धम्। तर्हि इदानीं तत्र आदौ तैजसः लक्षणं स्वरूपं च उक्तं। तर्कसङ्ग्रहस्य मते उष्णस्पर्शवत् तेजः इति तेजसः लक्षणम् अस्ति। तेजः इति नपुंसकलिङ्गशब्दः, अतः उष्णस्पर्शवत् इति मतुप्रत्ययान्तशब्दः नपुंसकलिङ्गे अस्ति। उष्णस्पर्शः अस्य अस्मिन् वा इति मतुप्रत्ययः। उष्णस्पर्शवत् तेजः इति तेजसः लक्षणम्। अस्य अर्थः अस्ति यद् यस्मिन् पदार्थे उष्णस्पर्शः वर्तते तद् तेजः इति। यदि कश्चित् पृच्छति जलं कदाचित् उष्णं भवति इत्युक्ते तत्र तेजसः लक्षणमाह दीपिकायाम् उष्णस्पर्शवत्, तर्हि तेजसलक्षणम् उष्णस्पर्शवत् तेजः। उष्णं जलम् इति प्रतीतेः तेजसम्बन्ध अनुविधायित्वात् न अतिव्याप्तिः। तर्हि इदानीं कोऽपि पृच्छति जलमपि कदाचित् उष्णं भवति खलु, तर्हि तेजसः लक्षणं तत्रापि गच्छति खलु, तर्हि अतिव्याप्तिः अस्ति खलु। तर्हि उष्णस्पर्शवत्वं जले अपि वर्तते खलु इति कश्चित् पृच्छति, पूर्वपक्षी पृच्छति जलमपि कदाचित् उष्णं भवति, तर्हि जलमपि तेजः किम् इति प्रश्नः। तर्हि तस्य उत्तरमस्ति जलस्य उष्णता तस्य स्वाभाविकी नास्ति। जले स्वभावतया स्वरूपतया तत्र उष्णत्वं न भवति। यदा अग्निना सह जलस्य संयोगः भवति तदा तेजसी अग्नौ यः स्पर्शः वर्तते तादृशस्पर्शः जले प्रविशति। अतः मूलतः उष्णता तेजसी एव अस्ति, न तु जले इति अत्र उक्तमस्ति। अतः उष्णं जलम् इति प्रतीतेः तेजसम्बन्ध अनुविधायित्वात् न अतिव्याप्तिः। तेजसम्बन्धेन एव जले उष्णत्वम् औष्ण्यं वर्तते, न तु स्वाभाविकतया, अतः न अतिव्याप्तिः। विषयं विभज्यते भौम इति। इदानीं तत्र
तत्र विषयः चतुर्विधः इत्यत्र मूले उक्तं खलु भौमदिव्य औदर्य अकरजभेदात् इति भौमतेजसः विषये इदानीम् अत्र उच्यमानमस्ति। ननु सुवर्णं पार्थिवं पीतत्वात् इत्युक्ते तस्मात् पूर्वं किञ्चित् तत्र वक्तव्यमस्ति। किम् इति चेत् तत्र उष्णस्पर्शवत् तेजः इति अस्माभिः उच्यते। कालः तु इत्युक्ते प्रथमतया केवलं स्पर्शवत् तेजः इति वदतु। किमर्थम् उष्णस्पर्शवत् इति वक्तव्यम् इति चेत् स्पर्शवत् तेजः इति वयं स्पर्शवत् इत्येव लक्षणमस्ति चेत् तर्हि स्पर्शः तु जले पृथिव्यां वायौ अपि स्पर्शः वर्तते अतः अतिव्याप्तिः भवति। अतिव्याप्तिवारणाय उष्णः इति शब्दः दातव्यः। उष्णस्पर्शवत्वं तेजसः लक्षणम्। तर्हि इदानीम् उष्णस्पर्शः इत्येव वयं वदामः। तर्हि कालः सर्वस्य आधारः अस्ति। अतः उष्णस्पर्शवत्वं कालिकसम्बन्धम् आदाय काले अपि भवति। अतः इदानीम् अतिव्याप्तिः भवति। अतः कालादौ अतिव्याप्तिवारणाय समवायेन इति पदमपि लक्षणे योजनीयं। समवायसम्बन्धेन तेजसि एव उष्णस्पर्शः भवति, न तु कालादौ। अतः अतिव्याप्तिः नास्ति। तर्हि पृथ्वी इदानीं पृथ्वी उष्णा, जलम् उष्णं, वायुः उष्णः इति अस्माकं उष्णस्पर्शवत्वप्रतीतिः भवति। तर्हि तादृशप्रतीतिः तु स्वाभाविकतया नास्ति। तत्र सर्वत्र तेजस्पर्शः तत्र वर्तते, तेजसः स्पर्शः तत्र वर्तते। अतः तत्र अर्थात् तेजसः सम्बन्धसत्त्वे एव पृथ्व्यादौ उष्णस्पर्शप्रतीतिः भवति। तादृशसम्बन्धः अभावे पृथ्व्यादौ उष्णस्पर्शस्य प्रतीतिः न भवति, प्रतीतेः अभावः एव भवति। इति एवं रीत्या अन्वयव्यतिरेकाभ्यां पृथ्व्यादौ तु उष्णस्पर्शः स्पर्शस्य प्रतीतिः भवति, न तु स्वभावतया। अथवा वयम् एवं वक्तुं शक्नुमः, भास्वरशुक्लरूपवत्वं तेजस्त्वम् इति वदामः चेत् तेजसः अपरलक्षणं। तर्हि वन्यादौ उष्णस्पर्शः अस्ति, वन्यादौ उष्णस्पर्शः अस्ति। आदित्यप्रभादौ भास्वरशुक्लरूपम् इत्युक्ते आदित्यप्रभायां भास्वररूपं, भास्वररूपं नाम यत्र अन्यं प्रकाशयति, यद् तादृश यद् परं प्रकाशयति तद् भास्वरं। तर्हि आदित्यादौ भास्वरं शुक्लरूपं च वर्तते। तर्हि इदानीं तत्र दीपिकायाम् अग्रे किम् उक्तम् इति चेत् विषयं विभज्यते भौम इति। ननु सुवर्णं पार्थिवं पीतत्वात् गुरुत्वात् हरिद्रावत् इति चेत् न। तर्हि इदानीम् अत्र इदानीं ग्रन्थकारः स्वर्णस्य विषये एकं विशेषं तर्कं प्रस्तौति। केचन वदन्ति यत् सुवर्णं पार्थिवम् अस्ति, यतः तत्र तस्मिन् सुवर्णे रूपं वर्तते, गुरुत्वं च वर्तते। अतः हरिद्रावत् सुवर्णमपि पार्थिवम् इति यदा वदति, पूर्वपक्षी वदति, परन्तु तादृशचिन्तनं त्रुटिपूर्णं वर्तते। यतोहि अत्र किम् अस्ति इति चेत् तदर्थम् अत्र दीपिकायाम् उक्तम् अस्ति, ननु स्वर्णं पार्थिवं पीतत्वात् गुरुत्वात् हरिद्रादिवत् इति चेत् न। अत्यन्त अनलसंयोगे सति घृतादौ द्रवत्वनाशदर्शनेन जलमध्यस्थघृतादौ द्रवत्वनाश अदर्शनेन असति प्रतिबन्धके पार्थिवद्रव्य द्रवत्वनाश अग्निसंयोगयोः कार्यकारणभाव अवधारणात्। इत्युक्ते तत्र तेजसः पार्थिवम् इति यदा वयं वदामः तर्हि इदानीं पार्थिवस्य कश्चन विशेषः, पार्थिवद्रव्यस्य कश्चन विशेषः वर्तते। तर्हि अत्र पार्थिवपदार्थस्य स्वभावः कथमस्ति इति चेत् अत्यन्त अग्निसंयोगः यदा भवति तदानीं पार्थिवपदार्थस्य नाशः भवति। तस्मिन् यद् द्रवत्वं वर्तते तस्यापि नाशः भवति। इदानीम् अत्र घृतं वर्तते, यदि घृतं वयं बहुकालं वयं तापयामः तर्हि तस्य द्रवत्वस्य नाशः भवति। परन्तु स्वर्णे एतादृशम् अस्ति वा? स्वर्णस्य यदा अग्नेः संयोगः भवति
तदानीं स्वर्णः नश्यति इति वा इति चेत् न, तथा नास्ति। तत्र स्वर्णः न नश्यति। तर्हि अतः कथं तत्र सुवर्णं पार्थिवम् इति वक्तुं शक्नुमः? सुवर्णस्य विषये अन्यदेव दृश्यते। सुवर्णम् इति अत्यन्तं वयं स्थापयामः तर्हि तस्य द्रवत्वं कदापि न नश्यति। तर्हि एतस्मात् अस्माभिः ज्ञायते यत् सुवर्णं पार्थिवं नास्ति। यत्र पार्थिवद्रव्येषु प्रतिबन्धकं किमपि नास्ति चेत् तर्हि अत्यन्त अनलसंयोगे सति यथा घृतादौ द्रवत्वस्य नाशः भवति। घृतादौ अग्निसंयोगः यदा भवति, परन्तु यदा घृतं वयं जलमध्ये वयं स्थापयामः, एकस्मिन् पात्रे वयं तत्र घृतं एकस्मिन् पात्रे जलं स्थापयित्वा तत्र वयम् अन्यस्मिन् पात्रे घृतं स्थापयामः चेत् तदानीं तत्र द्रवत्वस्य नाशः न भवति। तर्हि जलम् अत्र प्रतिबन्धकरूपेण वर्तते। तर्हि पार्थिवद्रव्यस्य द्रवत्वस्य नाशः भवति अग्निसंयोगेन। तर्हि अग्निसंयोगः अत्र कारणमस्ति द्रवत्वनाशः इति कार्यमस्ति। अतः कार्यकारणभावः तत्र निश्चितः अस्ति। सुवर्णस्य अत्यन्त अनलसंयोगे सति अनुचिद्यमानद्रवत्व अधिकरणत्वेन पार्थिवत्व अनुपपत्तेः। इत्युक्ते सुवर्णस्य विषये तथा वक्तुं न शक्नुमः। सुवर्णस्य यदा अत्यन्त अनलसंयोगे यदा अग्निना संयोगः भवति तदानीं तत्र द्रवत्वस्य नाशः न दृश्यते। अतः कथं सुवर्णं पार्थिवत्व अनुपपत्तेः, तत्र उपपत्तिः नास्ति, पार्थिवत्वम् इति वक्तुं न शक्यते। तस्मात् शीतद्रव्यद्रवत्वनाशप्रतिबन्धकतया द्रवद्रव्यान्तरसिद्धौ नैमित्तिकद्रवत्व अधिकरणतया जलत्व अनुपपत्तेः रूपवत्तया वायवादिषु अनन्तर्भावात् तैजसत्वं सिद्धम्। तर्हि इदानीं किं वदति इति चेत् अत्र सुवर्णं पार्थिवम् इति वक्तुं न शक्यते। तत्र सुवर्णे अन्यत् किञ्चित् द्रवद्रव्यान्तरम् अस्ति, अन्यत् किमपि द्रव्यम् अत्र अस्ति सुवर्णे। तद् द्रव्यं जलमस्ति वा इति चेत् तद् द्रव्यं जलं नास्ति। यतोहि जले यत् द्रवत्वम् अस्ति तद् तु सांसिद्धिकमस्ति, स्वभावतया जले द्रवत्वं वर्तते। सुवर्णे तु स्वभावतया द्रवत्वं न वर्तते। यदा अनलसंयोगः भवति, अग्निसंयोगः भवति, तदानीमेव द्रवत्वम् आयाति, तत् नैमित्तिकद्रवत्वं वर्तते। अतः सुवर्णे यत् द्रव्यान्तरं वर्तते इति उक्तं, तद् द्रव्यान्तरं जलं न भवितुम् अर्हति। यतोहि जले तु सांसिद्धिकद्रवत्वम् अस्ति, अत्र सुवर्णे नैमित्तिकद्रवत्वं वर्तते। अतः इदानीम् अत्र द्रव्यान्तरं यद् सुवर्णे वर्तते तद् वायुः अस्ति वा इति चेत् तत्र सुवर्णे तु रूपं वर्तते, अतः वायौ तु रूपं नास्ति। तर्हि कथं द्रव्यान्तरं वायुः भवितुम् अर्हति इत्युक्ते तत्र जलं नास्ति, पृथ्वी पार्थिवमपि नास्ति, यतोहि तत्र द्रवत्वनाशः भवति अग्निसंयोगेन। पार्थिवं नास्ति, जलं नास्ति, यतोहि जले तु सांसिद्धिकद्रवत्वं वर्तते, सुवर्णे तु नैमित्तिकद्रवत्वं। तर्हि वायुः अस्ति वा इति चेत् वायुः अपि नास्ति, यतोहि वायौ रूपं नास्ति, सुवर्णे रूपम् अस्ति। अतः आकाशकालदिक्कादि अपि न भवितुम् अर्हति, यतोहि सुवर्णे रूपम् अस्ति, आकाशकालदिक्कादिषु रूपं नास्ति। अतः परिशेषात् सुवर्णं तैजसम् इति सिद्ध्यति। परिशेषणायेन एतेषु न भवति चेत् तर्हि अन्ततो गत्वा किम् अवशिष्टम् इति चेत् तेजः एव अवशिष्टम्। अतः सुवर्णं तैजसम् इति निर्णेतुं शक्यते, तैजसत्वसिद्धिः। तत्र उष्णस्पर्शभास्वररूपयोः उपष्टम्बकपार्थिवरूपस्पर्शाभ्यां प्रतिबन्धात् अनुपलब्धिः। तस्मात् सुवर्णं तैजसम् इति सिद्धं। तर्हि इदानीम् अत्र प्रश्नः अस्ति, यदि सुवर्णं तेजः अस्ति, द्रव्यान्तरं तेजः अस्ति, तर्हि तत्र सुवर्णे अस्माभिः उष्णस्पर्शः अनुभोक्तव्यः खलु। तत्र उष्णस्पर्शः किमर्थं न भासते सुवर्णे इति इदानीम् अत्र प्रश्नः अस्ति। सुवर्णं तेजसं चेत् तत्र तेजसी तु उष्णस्पर्शः वर्तते, सुवर्णे अपि उष्णस्पर्शः स्यात्, परन्तु न ज्ञायते अस्माभिः उष्णस्पर्शः।
तर्हि किमर्थम् इति चेत् अस्य समाधानं दीपिकायाम् उक्तमस्ति यद् सुवर्णे पार्थिवभागाः अपि मिलिताः सन्ति। एते पार्थिवभागाः तेजसः उष्णत्वं भास्वरत्वं च आच्छादयन्ति। पार्थिवभागाः उष्णत्वं भास्वरत्वं च आच्छादयन्ति। यथा मेघैः सूर्यस्य प्रकाशः आच्छादितः भवति तथैव पार्थिवगुणैः सुवर्णस्य तैजसस्पर्शः अस्माभिः न ज्ञायते। अतः स्वर्णं मूलतः तेजः एव इति सिद्धम्। तर्हि अन्नभट्टः सुवर्णस्य तैजसत्वं तार्किकरूपेण साधयति। तर्हि इत्युक्ते स्वर्णं पार्थिवं वा तैजसं वा इति विषये विप्रतिपत्तिः अस्ति, अत्र क्लेशः अस्ति। पूर्वपक्षी वदति यत् स्वर्णं पीतत्वात् गुरुत्वात् च पृथ्वी अस्ति इति। तस्य खण्डनं कृत्वा अत्र सिद्धान्तः स्थापितः अस्ति। सुवर्णं तैजसम् अस्ति, न तु पार्थिवम् अथवा जलीयांशः। इत्युक्ते प्रमुख प्राधान्यरूपेण तैजसं वर्तते इति अत्र विषयः। इत्युक्ते तत्र यदि सुवर्णं केवलं पृथ्वी अभविष्यत् तर्हि तीव्र अग्निसंयोगेन तस्य द्रवत्वस्य नाशः अभविष्यत्, यथा घृतस्य भवति। परन्तु सुवर्णस्य द्रवत्वं न नश्यति। अतः सुवर्णे किमपि तादृशं द्रव्यं मिलितम् अस्ति यस्य द्रवत्वं स्वभावतः एव अग्निना न नश्यति। तत् द्रव्यं जलं नास्ति। यतोहि स्वर्णम् उष्णं कृते सति एव द्रवति, नैमित्तिकद्रवत्वं वर्तते। तद् द्रव्यान्तरं वायुः इति नास्ति वा अन्यद् द्रव्यं नास्ति, यतोहि सुवर्णं दृश्यते, तस्य रूपमस्ति, रूपत्वात्। अतः सुवर्णं मूलतः तेजः एव भवति। इत्युक्ते अत्र निष्कर्षः अस्ति, सुवर्णं वस्तुतः तैजसं द्रव्यम् अस्ति, परन्तु पार्थिवभागैः सह मिश्रितम् अस्ति। अत्र अनुच्छिद्यमानं द्रवत्वम् एव सुवर्णस्य तैजसत्वे मुख्यं प्रमाणम्। अनुच्छिद्यमानं द्रवत्वम् इत्युक्ते तादृशद्रवत्वं यस्य नाशः न भवति सुवर्णे, तदेव प्रमाणं यत् सुवर्णं तैजसत्वं तैजसम् इति तदेव प्रमाणम्। इत्युक्ते तत्र तेजसः स्वाभाविके लक्षणम् उष्णस्पर्शः तथा भास्वररूपं, परन्तु सुवर्णे वयम् उष्णत्वं न अनुभवामः। तस्य वर्णः अपि भास्वरशुक्लः नास्ति, परन्तु पीतः अस्ति। तर्हि सुवर्णे शुद्धं तेजः एकाकी न तिष्ठति। तत्र पार्थिवभागाः अपि उपस्तम्भकतया इत्युक्ते आधाररूपेण वर्तन्ते। एते पार्थिवभागाः अतीव प्रबलाः भवन्ति। तर्हि पृथिव्यां यः अनुष्णाशीतस्पर्शः अस्ति तथा च यः पीतवर्णः अस्ति, द्वौ तेजसः स्वाभाविकम् उष्णत्वं भास्वरत्वं च आच्छादयति। अतः यथा मेघाः सूर्यस्य प्रकाशम् मेघैः सूर्यस्य प्रकाशः आच्छादितः भवति, तदा प्रकाशस्य अनुपलब्धिः भवति। तथैव अत्र पार्थिवगुणैः तैजसः गुणानां प्रतिबन्धः अस्ति। यतः स्वर्णस्य द्रवत्वम् अत्यन्त अग्निसंयोगे अपि न नश्यति, अतः तस्य पार्थिवत्वं तु असिद्धम्। यदा पार्थिवत्वं बाधितं भवति तदा तस्य तैजसत्वम् अस्माभिः स्वीकर्तव्यमेव। उष्णतायाः अदर्शनं तु केवलं पार्थिवसम्पर्कात् अस्ति, न तु तैजसः अभावात्। एवं सुवर्णं तैजसं द्रव्यम् इति तार्किकरीत्या वयं साधयितुं शक्नुमः इति अत्र विषयः अस्ति। तर्हि इति अत्र उक्त्वा अत्र वयम् अद्यतनविषयं समापयामः। धन्यवादः, नमस्कारः।